जय गुरुजी। अथ श्री शिव महापुराणे चतुर्थ्या कोटिरुद्र संहिता अथैकोनविंशोऽध्यायः। सूत उवाच नरनारायणाख्यो या अवतारो हरे द्विजा ते पाते भारते खण्डे बदर्याश्रम एव हि ताभ्यां सम्प्रार्थितं शम्भु पार्थिवे पूजनाय वै आयाति नित्यं तल्लिङ्गे भक्ताधीनतया शिव एवं पूजयतो शम्भु तयोर्विष्णुवतारयो चिरकालो व्यतीयाय शैवयोर्धर्मपुत्रयो एकस्मिन् समये तत्र प्रसन्न परमेश्वर प्रत्युवाच प्रसन्नोऽस्मि वरो मे व्रीयतामिति इत्युक्ते च तदा तेन नरो नारायण स्वयम् उचतुर्वचनं तत्र लोकानां हितकाम्यया नरनारायणावूचतु नरनारायण उवाच यदि प्रसन्नो देवेश यदि देयो वरस्यया स्थीयतां स्वेन रूपेण पूजार्थं शङ्कर स्वयं। सूत उवाच इत्युक्तस्तु तदा तव्यं केदारे हिमसंश्रये स्वयं च शङ्करस्तस्थो ज्योतिरूपो महेश्वर ताभ्यां च पूजितश्चैव सर्वदुःखभयापः लोकानामुपकारार्थं भक्तानां दर्शनाय वै स्वयं स्थितस्तदा शम्भु केदारेश्वर संज्ञक भक्ताभीष्टप्रदो नित्यं दर्शनार्चनादपि देवास्य पूजयन्तिह ऋषयश्च पुरातना मनोभीष्टं फलं ते सुप्रसन्नान् महेश्वरात् भवस्य पूजनान् नित्यं बदर्याश्रमवासिनः प्राप्नुवन्ति यतसो हि भक्ताभीष्टप्रदः सदा तदीनं हि समारभ्य केदारेश्वर एव च पूजितो येन भक्त्या वै दुःखं स्वप्नेऽपि दुर्लभम् यो वै हि पाण्डवान् दृष्ट्वा महिषं रूपमास्थितः मायामास्थाय तत्रैव पलायनपरोऽभवत् धृतश्च पाण्डवैस्तत्र यवाह्यमुखतया स्थितः पुच्छं चैव धृतं तैस्तु प्रार्थितश्च पुनः पुनः तद्रूपेण स्थितस्तत्र भक्तवत्सल नाम भाग नयपाले शिरोभागो गतस्तद्रूपतः स्थितः तथैव पूजनान्नित्य आज्ञां चैवाप्यदात् तथा पूजितश्च स्वयं शम्भुस्तत्रस्थो वरानदात् पूजयित्वा गतास्ते तु पाण्डवा मुदितास्तदा लब्ध्वा चितेप्सितं सर्वं विमुक्ता सर्वदुःखतः तत्र नित्यं हर साक्षात् क्षेत्रे केदारसंज्ञके भारतीभिः प्रजाभिश्च तथैव परिपूज्यते तत्रत्यं वलयं यो वै ददाति हरवल्लभम् हररूपान्तिकं तच्च हररूपसमन्वितं तथैव रूपं दृष्ट्वा च सर्वपापे प्रमुच्यते जीवन्मुक्तो भवेत् सोऽपि योगतो बदरीवने दृष्टा रूपं नरस्यैव तथा नारायणस्य हि केदारेश्वर शम्भोश्च मुक्तिभागी न संशय केदारेशस्य भक्त्या
ये मार्गस्थास्तस्य वै मृता तेऽपि मुक्ता भवन्त्येव नात्र कार्याय विचारणा गत्वा तत्र प्रीतियुक्त केदारेशं प्रपूज्य च तत्रत्यमोदकं पीत्वा पुनर्जन्म न विन्दति। खण्डेऽस्मिन् भारते विप्रा नरनारायणेश्वर केदारेश प्रपूज्यश्च सर्वैर्जीवैः सुभक्तितः अस्य खण्डस्य स स्वामी सर्वेषोऽपि विशेषतः सर्वकामप्रदः शम्भु केदाराख्यो न संशय एतद्वचः समाख्यातं यत् पृष्ठमृषि सत्तमा श्रुत्वा पापं हरेत् सर्वं नात्र कार्या विचारणा। इति श्री शिव महापुराणे चतुर्थ्या कोटिरुद्रसंहितायां केदारेश्वर ज्योतिर्लिंग महात्म्य वर्णनं नाम 19 अध्यायः। जय गुरुजी।